ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं वरसुमिरवराभिधिहस्तं प्रसन्नं पद्मासीनं समन्तास्तुतुर्मुर्गणे व्याघ्रकृतिं वसानं विश्वाद्यं विश्ववन्द्यं निखिलभयहरं पञ्चवक्त्रं त्रिनेत्रम्। ॐ श्री साम्ब सदाशिवाय नमः। हरिः ॐ गणानां त्वा गणपतिगुं हवामहे, प्रियाणां त्वा प्रियपतिगुं हवामहे, निधीनां त्वा निधिपतिगुं हवामहे। वशो मम अहमजानि गर्वधमा त्वमजासि गर्वधमा। गायत्री दृष्टुं जगत्यनुष्टुभङ्ग्या सह बृहतुष्ण्या ककुप्सूचिभिः सम्यन्तु त्वा। द्विवदाजाश्चतुर्वदास्त्रिवदाजाश्च खट्वदाः विछन्दाजाश्च सछन्दाः सूचिभिः सम्यन्तु त्वा। सह सोमाः सह छन्दसयावृतः सह ब्रह्मारिखयः सप्तदेव्याः पूर्वे काम्बन्तामनुदशधीरा अन्वालेभिरेरथ्यो नरस्मिन्न जजाग्रतो दूरमुदयति देवं तदु सुप्ततथैवेति। दूरं ज्योतिगाञ्ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु। जेन कर्माण्यवसो मनीघृणो जज्ञे गृणवन्तधिधे गुधीराः जदपूर्वं जक्षमन्तः व्रजानां तन्मे मनः शिवसङ्कल्पमस्तु। जद्वृद्यानमुदचेतो दधिश्च ज्योतिरन्तर्मृतं प्रजासु यस्मान्नरिते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु। येनेदं भूतं भुवनं भविष्यद्परिगृहीतममृतेन सर्वं मा येन जग्नस्तायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु। यस्मिन् ऋचः सामजो मुखि यस्मिन् प्रतिष्ठिता रत्ना भाविवाराः यस्मिन् चितगुं सर्वमोदं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु। सुखारथिरस्त्वा निवयन्मनुख्यानेनीयतेभिः सुविर्वार्जिन इव प्रतिष्ठं जदजिरञ्जविष्टं तन्मे मनः शिवसङ्कल्पमस्तु। हरिः ॐ सहस्रशीरखा पुरुषः सहस्राक्षः सहस्रपादः स भूमिगुं सर्वतस्कृत्वादधिष्ठितसाङ्गुलं मा पुरुष एवेदगुं सर्वं जद्भूतं च भाव्यं मा उदामृतदस्वैशानो जदन्नेनातिरोहति। एतावानस्य महिमातो जायाश्च पुरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्ध उदयत्पुरुषः पादो सेहा भवत् पुनः ततो विक्वं व्यक्रामशासनानसने अभि ततो विराट जायत विराजो अधिपूरुषः स जातो अतरिचत पश्चात् भूमिमतो पुरः तस्माद् सर्वभूतः संवृतं बृहदाज्यं मा वसुस्ताचक्रे वायव्यानारण्या ग्राम्या च जे तस्माद् सर्वभूतारि च सामानि जन्मिरे छन्दागुंसि जन्मिरे तस्माज्जदु तस्मादजायत तस्मादस्वा अजायन्त जेके चो भयादत गावो हजन्निरे तस्मात् तस्माज्जाता अजावयः तं यज्ञं वरहि किं प्रोक्षन् पुरुषं जातमग्रदः तेन देवा अयजन्त साध्यारिगयश्च जे तद्पुरुषं व्यदधुः कतिधा व्यकल्पयन्नामुखं किमस्यासीत् किं बाहु किमोरो वादा उच्येते ब्राह्मणोऽस्य बाहुराजन्यः कृतः ऊरु तदस्य जद्वैस्य पद्भ्यागुं अजायत चन्द्रमा मनसो जातचक्षोः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत नाभ्या आसीदन्तरिक्षगुं शिष्णोद्यौः समवर्तत वद्भ्यां भूमिर्दिशः श्रोत्रात् तथा लोकान् अकल्पयन् यत्पुरुषेण हविखा देवा जज्ञमतन्वत वसन्तोऽस्यासीदाज्यङ्ग्रेक्मैक्मः सरथविः सप्तास्यासन्वरिधयस्त्री सप्तसमिधः कृताः देवा यजन्तन्वान अवधन् पुरुषं वसुं मा जज्ञेन जज्ञमयजन्त देवा। तानि धर्माणि प्रथमान्यासन्न तेहनाकं महिमानः सचन्द्र यत्र पूर्वे साध्याः सन्ति देवाः अद्भ्यः सम्भृतः पृथिवीरसा च विश्वकर्मणः समवर्तताग्रे तस्य तुष्टा विदधद्रूपमेति तन्मृतस्य देवत्वमाजानमग्रे वेदाहमेदं मुरुगं महन्तमादित्यवर्णं तमसः परस्तात् त्वमेव विदित्वा तिमितुमेति नान्यः पन्था विद्यते यनाय प्रजापति चरति गर्भे अन्तर्जायमानो बहुधा विजायते तस्य योनिं परिवशन्ति धीरा तस्मिन् हतस्तुर्भुवनानि विश्वा जो देवेभ्यः आतपतिजो देवानां पुरोहितः पूर्वो जो देवेभ्यो जातो नमो रुचाय ब्राह्मणे रुचं ब्राह्मं जनयन्तो देवा अग्रे तदब्रुवन् जस्त्वेवं ब्राह्मणो विद्यातस्य देवा असन्वसे श्रीश्च ते लक्ष्मी च पत्न्यां बहोरात्रे पार्श्वे नक्षत्राणि रूपमस्मिनो व्यातं मा इष्णन्निघाणं ॐ मयि खाणा सर्वलोकं मयि खाणा। हरिः ॐ मा आसुः सिसानो वृषभो न भीमो घना घना सोवणचरिखणीनां मा सङ्क्रन्दनो निमिष एकवीरः शतगुं सेना अजयसाकमिन्द्रः सङ्क्रन्दनेना निमिषेण जिष्णुना जुकारेण दुश्चवनेन दिष्णुना तदिन्द्रेण जय ततसहं जुधो नर इकुहस्तेन विष्णा सैकुहस्ते सनिसङ्गर्विवसे सगुं शिष्टा सैद इन्द्रो गणेना सगुं शिष्टो सोमपाबाहुर्धन्वा प्रतिहिताभिरस्ता बृहस्पते परिधीयान् रथेन रक्षोहा मित्राम् अपवादमानः प्रभञ्जन् सेनाः प्रमणो जुधा जयन्नस्माकमेदविता रथानां मा बलविज्ञाय स्तवीरः प्रवीरः सहस्वान् वाजी सहमान उग्रः अभिवीरो अभिसत्त्वा सहोजा जैत्रमिन्द्ररथमातिष्ठ गोवित गोत्रविदं गोविदं वज्रबाहुञ्जयन्तम् प्रणन्तमोजसा इमगुं सजाता अनुवीर्यध्वमिन्द्रगुं सगायो अनुसभगुं रभध्वम् अभिगोत्राणि सहसा गाहमानो दयो वीरः सतमन्युरिन्द्रः दुश्चवनः व्रतनाखाटित्योऽस्माकगुं सेना अवतु प्रियोत्सो इन्द्र आसा नेता बृहस्पतिर्दक्षिणा यज्ञः पुर एतु सोमः देवसेना नाम विभञ्जतेन जयन्तीनां मरुतो यन्त्वग्रह्म इन्द्रस्य विष्णौ वरुणस्य राज्ञ आदित्यानां मरुतागुं सतरौ ब्रह्म महामनसा भुवनच्यवानां घोघो देवानां जयतामुदस्तात् उदरखयमघवन्नाजुधान्युत्सत्वना मामकानामनागुंसि उदहत्वाजिनां वाजिनान्युदधानां जयन्ता जन्तु घोघा अस्माकमिन्द्र समित्रे खुदजे खस्माकं जाइखवस्ता जयन्तो अस्माकं वीरा उतरे भवन्तु तस्मा उदेवा अवताहवे को अमीकाञ्चितं प्रतिलोभयन्ति ग्रहाणां वा नपे परेहि अभिप्रेहि निर्धारितु शोकैरन्धेना मित्रस्तमसा सचन्तामा अवशिष्टा परावद सरभ्ये ब्रह्मसगुंसिते गच्छामित्रान् भवद् मामीकां कञ्चनोचिकः प्रेता जयता नर इन्द्रो वः सर्मजचदो उग्रावः सन्तु बाहवो नादृचा यथा सदा असूया सेना मरुतः परेकामभेति न ओजसा स्प्रदमाना ताङ्गोहत तमसा पव्रते न जथामि अन्यो अन्यन्न जानन्न चक्रबाणः संवदन्ति कुमारा विशिखा इव तन्न इन्द्रो बृहस्पतिरदितिः सर्मजचतो विश्वाहा सर्मजचतो मर्माणि ते वर्मणा छादयामि सोमस्त्वा राजा मृतेनानुवस्ताम उरोर्वरीयो वरुणस्ते कृणोतु जयन्तं त्वानुदेवा मदन्तो।